शयो मातर्षणाः प्रतिष्ठातुं शतधाहि समाहितातो प्रधायतुं शिवानश्चन्दमा भवन्तु दिव्यानापौषधयः मुरलीका सरस्वती मातेज्योमसन्दृशे संवत्सरमेतद्वृतं जरेयुं गौवामासौ नियमस्तमासेन तस्मिन् नियमविशेषाः वृषभनमृगोपस्पर्शे यदर्थकालपानभक्तस्याद् अहवहत्वाभैक्षमश्रीयाद् औदम्बरीभियस्वविद्भिरज्ञं वदजनेद् पुनर्मामैश्वर्याङ्गेतानानमाघेन उद्धृतरिपूताभिरद्धेष्टार्यं कुर्वीता वदञ्जयमानम् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः अदभ्यः संवत्सराय अरुणायारुणायेति व्रतहोमाः प्रवद्यमदादेशः अरुणाष्टाण्डऋषयः अरण्ये धीरेरम् भद्रं जन्मेभिर्यज्ञपित्वा अहानाम्नि धीरोदगगं समाचार्यो दद्यात् शिवानश्चन्दमेत्योषधीनालभते सुमृणीकेति भूमिं एवमुपपद्ये तेन दक्षिणा तदुं संवायश्च भौमो अन्यत्वा शुक्लौ यथा शक्तिवान् एवद्यस्वाध्याय धर्मेण अरण्यधीयेता तपस्वी पुण्यो भवति भद्रं गणेभिर्शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः